नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं तत् जयमुदीरये। ॐ अथ सकल सौभाग्यदायक श्री विष्णु सहस्रनाम स्तोत्रम्। शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्रद्यः पारिषद्यः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पुत्रमकल्मषम् पराशरात्मजं वन्दे सुखतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वसिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै वैष्णवे प्रभु विष्णवे। ॐ नमो विष्णवे प्रभु विष्णवे। श्रुत्वधर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्रायुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परममतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। जगत्प्रभुं देवदेवमन्तनं पुरुषोत्तमं स्तुवन् नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्राह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाख्यं स्तवैरर्चेर्नरः सदा। परमं यो महतेजः परमं यो महतपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्यः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देव भगवान् देवकीसुतः। अमृतं सुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियोज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यन्तं नमामि पुरुषोत्तमम्। ॐ अस्य श्रीविष्णुर्दिवसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यास भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायण देवता। अमृतं सुद्भवो भानुरीति बीजं देवकीनन्दनः स्रष्टेति शक्तिः उद्भवः क्षोभण देव इति परममन्त्रः। शङ्खभुनन्दकी चक्रीति कीलकम् साङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामसामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः। ऋतुसुदर्शनः काल इति दिग्बन्धः। श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामस्तोत्रपाठे विनियोगः। ॐ शिरसि वेदव्यासऋषये नमः। मुखे अनुष्टुप् छन्दसे नमः। हृदि श्रीकृष्णपरमात्मदेवतायै नमः। गृहे अमृतांशुद्भवो भानुरिति बीजाय नमः। पादयोर्देवकीनन्दनः सृष्टिति शक्तये नमः। सर्वाङ्गे शङ्खभुनन्दकी चक्रिति कीलकाय नमः। करसम्पुटे मम श्रीकृष्णप्रीत्यर्थे जपे विनियोगाय नमः। ॐ श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ॐ श्रीविष्णवे च विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्।